नमस्ते प्रिय प्रेक्षकाः। अतः श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः 22तमः श्लोकः अहमत्र पठामि। न मेवार्थासि कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि। अतः श्लोकस्य अस्य पदच्छेदः न मे पार्थ अस्ति कर्तव्यं त्रिषु लोकेषु किञ्चन न अनवाप्तम् अनावप्तं वर्ते एव च कर्मणि। अनन्तरमस्य अन्वयः हे पार्थ मे कर्तव्यं न अस्ति त्रिषु लोकेषु अनवाप्तम् अवाप्तव्यं किञ्चन न अभि कर्मणि वर्ते एव। अन्ते श्लोकस्य सारांशश्च भगवान् कृष्णः अर्जुनं प्रति इत्थं वदति, भो अर्जुन मया आचरितं यत् किमपि कर्म नास्ति त्रिषु लोकेषु लभ्यम् अलभ्यं वा नास्ति तथापि अहं सदा कर्मनिरतः एव भवामि च। धन्यवादः।